राम सर्वेभ्यः स्वागतम्। वेलकम टू लर्निंग टू चैंट श्रीमन्नारायणीयम क्लास 66। गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो श्रीकान्तो मातुलो यस्य जननी सर्वमङ्गला जनकः शङ्करो देवः तं वन्दे कुञ्जराननं पीताम्बरं करविराजित शङ्ख चक्र कौमोदकी सरसिजं करुणासमुद्रं राधा सहायमति सुंदर मंदहासं वातालयेश मनिषं हृदि भावयामि। We will begin with revision from 35.1. That is the current dashakam. Who is revising? You can switch on your video and audio. Start Spurti. अथ पञ्चत्रिंशत्तमं दशकम्। नीतः सुग्रीवमैत्रीं तदनु हनुमता दुन्दुभेः कायमुच्चैः क्षिप्त्वाङ्गुष्ठेन भूयो लुलुबिथयुगपत्पत्रिणा सप्तसालान् हत्वा सुग्रीवघातोऽत्यतमतुलबलं वालिनं व्याजवृत्या वर्षावेलामनैषीर्विरहतरलितस्त्वं मतङ्गाश्रमान्ते सुग्रीवेणानुजोक्त्या सभयमभियताप्यूहितां वाहिनीं तां रुक्षाणां वीक्ष्य दिक्षु द्रुतमथ दयितामार्गणायावनं राम सन्देशं चाङ्गुलीयं पवनसुतकरे प्रादिशो मोदशाली मार्गे मार्गे ममार्गे कपिभिरपि तदा त्वत्प्रिया सप्रयासैः त्वद्वार्ता कर्णनोद्यद्गरुदुरुजव सम्पाति वाक्य प्रोत्तीर्णार्णोधिरन्तर्नगरि जनकजां वीक्ष्य दत्त्वाङ्गुलीयम् प्रक्षुत्योद्यानमक्षक्षपणचणरणः सोढबन्धो दशास्यम् दृष्ट्वा प्लुष्ट्वा च लङ्कां झटिति स हनुमान् मौलिरत्नं ददौ ते त्वं सुग्रीवाङ्गदादिप्रबलकपि च मूचक्रविक्रान्त भूमि चक्रोभिक्रम्य पारे जलधि निशिचरेन्द्रानुजाश्रीयमाणः तत्रोक्तां शत्रुवार्तां रहसि निशमयन् प्रार्थना पार्थ्य रोष प्रास्ताग्नेय स्त्रतेजस्त्रसदुदधिगिरा लब्धवान् मध्यमार्गम्। Good. From Shloka 5, Arjun. कीशैराशान्तरोपाहृतगिरिनिकरैः सेतुमाधाप्ययातः यातून्यामर्द्यदंष्ट्रा नखशिखरिशिलासालशस्त्रैः स्वसैन्यैः व्याकुर्वन् सानुजस्त्वं समरभुवि परं विक्रमं शक्रजेत्रा वेगान्नागास्त्रबद्धः पतगपतिगरुन्मारुतैर्मोचितो भूः सौमित्रिस्त्वत्र शक्तिप्रहृतिगलदसुर्वादजानीतशैलघ्र शक्तिप्रहृतिगलदसुर्वातजानीतशैलघ्राणात् प्राणानुपेतो व्यकृणुत कुसृतिश्लाघिनं मेघनादम् मायाक्षोभेषु वै भीषणवचन
मायाक्षोभेषु वैभीषणवचनहृतस्तम्भनः कुम्भकर्णम् सम्प्राप्तं कम्पितोर्वीतलमखिलचमूभक्षिणं व्यक्षिणोस्त्वं गृह्णन् सम्प्रेषितरथकवचौ रावणेनाभियुध्यन् ब्रह्मास्त्रेणास्य भिन्दन् गलततिमबलामग्निशुद्धां प्रगृह्णन् देवश्रेणीवरोज्जीवितसमरमृतैरक्षतैर्ऋक्षसङ्ख्यैः लङ्काभर्त्रा च साकं निजनगरमगाः सप्रियः पुष्पकेण प्रीतो दिव्याभिषेकैरयुतसमधिकान् वत्सरान् पर्यरंसीः मैथिल्यां पापवाचा शिव शिव किल तां गर्भिणीमाभ्यहासीः शत्रुघ्नेनार्दयित्वा लवणनिशिचरं प्रार्दयशूद्रपाशं तावद् Ardayashudra. Shu is ukara dirgha. शत्रुघ्नेनार्दयित्वा लवणनिशिचरं प्रार्दयशूद्रपाशं तावद्वाल्मीकिगेहे कृतवसतिरुपासूतसीतासुतौ ते Good. Well, difficult verses, nicely you have told. Shloka 9, new shloka. Rishita. वाल्मीकेः त्वत्सुत उद्गापित मधुरकृतेः आज्ञया यज्ञवाटे सीतां त्वयि आप्तुकामे क्षितिम् अविशत् असौ त्वञ्च कालार्थितो भूः हेतोः सौमित्रिघाती स्वयमथ सरयूमग्न निःशेषभृत्यैः साकं नाकं प्रयातः निजपदं
निजपदम् अगमः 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 देव वैकुण्ठमाद्यम् देववैकुण्ठमाद्यम् देववैकुण्ठमाद्यम् वाल्मीकेः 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 त्वत्सुतोद्गापित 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 वाल्मीकेस्त्वत्सुतोद्गापित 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 मधुरकृतेः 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 आज्ञया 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 मधुरकृतेराज्ञया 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 यज्ञवाटे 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 सीतान्त्वयि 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 आप्तुकामे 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 क्षितिमविशदसौ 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 त्वञ्च कालार्थितो भूः त्वञ्च कालार्थितो भूः त्वञ्च कालार्थितो भूः हेतोः सौमित्रिघाती हेतोः सौमित्रिघाती हेतोः सौमित्रिघाती स्वयमथ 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 सरयूमग्न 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 निःशेषभृत्यैः इश्शेषभृत्यैः इश्शेषभृत्यैः सरयूमग्ननिःशेषभृत्यैः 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 साकं नाकं प्रयातः साकं नाकं प्रयातः साकं नाकं प्रयातः निजपदमगमः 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 देववैकुण्ठमाद्यम् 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 वाल्मीकेस्त्वत्सुत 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 उद्गापितमधुरकृतेः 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 वाल्मीकेस्त्वत्सुतोद्गापितमधुरकृतेः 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 आज्ञया यज्ञवाटे आज्ञया यज्ञवाटे आज्ञया यज्ञवाटे वाल्मीकेस्त्वत्सुतोद्गापितमधुरकृतेराज्ञया यज्ञवाटे वाल्मीकेस्त्वत्सुतोद्गापितमधुरकृतेराज्ञया यज्ञवाटे वाल्मीकेस्त्वत्सुतोद्गापितमधुरकृतेराज्ञया यज्ञवाटे सीतान् त्वय्याप्तुकामे
सीतान् त्वय्याप्तु कामे सीतान् त्वय्याप्तु कामे क्षितिमविशदसौ क्षितिमविशदसौ त्वञ्च कालार्थितो भूः त्वञ्च कालार्थितो भूः त्वञ्च कालार्थितो भूः सीतान् त्वय्याप्तु कामे क्षितिमविशदसौ त्वञ्च कालार्थितो भूः सीतान् त्वय्याप्तु कामे क्षितिमविशदसौ त्वञ्च कालार्थितो भूः सीतान् त्वय्याप्तु कामे क्षितिमविशदसौ त्वञ्च कालार्थितो भूः हेतोः सौमित्रिघाती हेतोः सौमित्रिघाती हेतोः सौमित्रिघाती स्वयमथ सरयूमग्न स्वयमथ सरयूमग्न निःशेषभृत्यैः निःशेषभृत्यैः हेतोः सौमित्रिघाती स्वयमथ सरयूमग्न निःशेषभृत्यैः हेतोः सौमित्रिघाती स्वयमथ सरयूमग्ननिःशेषभृत्यैः हेतोः सौमित्रिघाती स्वयमथ सरयूमग्ननिःशेषभृत्यैः साकन्नाकं प्रयातः साकन्नाकं प्रयातः निजपदमगमः निजपदमगमः देववैकुण्ठमाद्यम् देववैकुण्ठमाद्यम् साकन्नाकं प्रयातो निजपदमगमो देववैकुण्ठमाद्यम् साकन्नाकं प्रयातो निजपदमगमो देववैकुण्ठमाद्यम् साकन्नाकं प्रयातो निजपदमगमो देववैकुण्ठमाद्यम् वाल्मीकेस्त्वत्सुतोद्गापितमधुरकृतेराज्ञया यज्ञवाटे सीतां त्वय्याप्तु कामे क्षितिमविशदसौ त्वञ्च कालार्थितो भूः हेतोः सौमित्रिघाती स्वयमथ सरयूमग्ननिःशेषभृत्यैः साकन्नाकं प्रयातो निजपदमगमो देववैकुण्ठमाद्यम् वेरी गुड श्लोक 10 स्फूर्ति Sorry, I could not hear. Soyam मर्त्यावतारः तव खलु नियतं मर्त्य शिक्षार्थमेव शिक्षार्थमेवं विश्लेषार्तिः निरागः त्यजनम् अपि भवेत् कामधर्म
अतिशक्त्या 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 नो चेत् नो चेत् नो चेत् स्वात्मानुभूतेः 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 क्वनु तव क्वनु तव मनसः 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 विक्रिया चक्रपाणे विक्रिया चक्रपाणे विक्रिया चक्रपाणे सत्वं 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 तत्त्वैकमूर्ते सत्वैकमूर्ते सत्वैकमूर्ते पवनपुरपते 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 व्याधुनो व्याधुनु व्याधुनु व्याधितापान् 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 सोऽयं मर्त्यावतारः सोऽयं मर्त्यावतारः सोऽयं मर्त्यावतारः तव खलु नियतं तव खलु नियतं तव खलु नियतं मर्त्यशिक्षार्थमेवं मर्त्यशिक्षार्थमेवं विश्लेषार्तिः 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 निरागः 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 विश्लेषार्तिर्निरागः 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 त्यजनमपि भवेत् यजनमपि भवेत् यजनमपि भवेत् कामधर्म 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 अतिशक्त्या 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 कामधर्मातिशक्त्या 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 नो चेत् नो चेत् नो चेत् स्वात्मानुभूतेः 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 क्वनु तव मनसः क्वनु तव मनसः क्वनु तव मनसः विक्रिया चक्रपाणे विक्रिया चक्रपाणे विक्रिया चक्रपाणे सत्वं सत्त्वैकमूर्ते सत्वं सत्त्वैकमूर्ते सत्वं सत्त्वैकमूर्ते पवनपुरपते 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 व्याधुनो व्याधुनु व्याधुनु व्याधितापान् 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 व्याधुनु व्याधितापान् व्याधुनु व्याधितापान् व्याधुनु व्याधितापान् सोऽयं मर्त्यावतारस्तव खलु सोऽयं मर्त्यावतारस्तव खलु सोऽयं मर्त्यावतारस्तव खलु नियतं मर्त्यशिक्षार्थमेवं नियतं मर्त्यशिक्षार्थमेवं नियतं मर्त्यशिक्षार्थमेवं सोऽयं मर्त्यावतारस्तव खलु नियतं मर्त्यशिक्षार्थमेवं
सोऽयं मर्त्यावतारस्तव खलु नियतं मर्त्यशिक्षार्थमेवं सोऽयं मर्त्यावतारस्तव खलु नियतं मर्त्यशिक्षार्थमेवं विश्लेषार्तिर्निरागस्त्यजनम् विश्लेषार्तिर्निरागस्त्यजनम् अपि भवेत् कामधर्मातिसक्त्या अपि भवेत् कामधर्मातिसक्त्या अपि भवेत् कामधर्मातिसक्त्या विश्लेषार्तिर्निरागस्त्यजनमपि भवेत् कामधर्मातिसक्त्या विश्लेषार्तिर्निरागस्त्वजनमपि भवेत् कामधर्माति विश्लेषार्तिर्निरागस्त्यजनमपि भवेत् कामधर्मातिसक्त्या विश्लेषार्तिर्निरागस्त्यजनमपि भवेत् कामधर्मातिसक्त्या नो चेत् स्वात्मानुभूतेः क्वनु नो चेत् स्वात्मानुभूतेः क्वनु नो चेत् स्वात्मानुभूतेः क्वनु तव मनसो विक्रिया चक्रपाणे तव मनसो विक्रिया चक्रपाणे तव मनसो विक्रिया चक्रपाणे नो चेत् स्वात्मानुभूतेः क्वनु तव मनसो विक्रिया चक्रपाणे नो चेत् स्वात्मानुभूतेः क्वनु तव मनसो विक्रिया चक्रपाणे नो चेत् स्वात्मानुभूतेः क्वनु तव मनसो विक्रिया चक्रपाणे सत्त्वं सत्त्वैकमूर्ते सत्त्वं सत्त्वैकमूर्ते सत्त्वं सत्त्वैकमूर्ते पवनपुरपते व्याधुनुव्याधितापान् पवनपुरपते व्याधुनुव्याधितापान् पवनपुरपते व्याधुनुव्याधितापान् सत्त्वं सत्त्वैकमूर्ते पवनपुरपते व्याधुनुव्याधितापान् सत्त्वं सत्त्वैकमूर्ते पवनपुरपते व्याधुनुव्याधितापान् सत्त्वं सत्त्वैकमूर्ते पवनपुरपते व्याधुनुव्याधितापान् सोऽयं मर्त्यावतारस्तव खलु नियतं मर्त्यशिक्षार्थमेवं विश्लेषार्तिर्निरागस्त्यजनमपि भवेत् कामधर्मातिसक्त्या नो चेत् स्वात्मानुभूतेः क्वनु तव मनसो विक्रिया चक्रपाणे सत्त्वं सत्त्वैकमूर्ते पवनपुरपते व्याधुनुव्याधितापान् इति श्रीमन्नारायणीये इति श्रीमन्नारायणीये इति श्रीमन्नारायणीये श्रीरामावतारन्नाम श्रीरामावतारन्नाम पञ्चत्रिंशत्तमं दशकं समाप्तम् पञ्चत्रिंशत्तमं दशकं समाप्तम् पञ्चत्रिंशत्तमं दशकं समाप्तम् इति श्रीमन्नारायणीये श्रीरामावतारं नाम पञ्चत्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते। Next dashakam is Parashurama Avatara. After this, we go to Krishna Avatara in 37.
from there on, it is only Krishna Avatara from 37 onwards. So last Dashakam, this is again from different parts in the Bhagavata. Shardula Vikridam, we have seen this Chandas multiple times. First time we have seen the second Dashakam, I think in a couple of other places. Shardula Vikridam, you know, 19, 12 plus 7. It's the Chandas. Amogha, Shloka 1. Atrev putrataya puratvam anasuyayam hi dattaabhidhaha jataha shishya nibandha tandritamanaha swasthaha charan kantaya drishto bhaktatamena hehaya mahipalena tasmai varan ashtaishwarya mukhan pradaya daditha svenaiva chante vadham Atrev putrataya puratvam anasuyayam hi dattaabhidhaha jata shishya nibandha tandritamanaha swasthascharan kantaya swasthascharan kantaya drishto bhaktatamena hehaya mahipalena tasmai varan ashtaishwarya mukhan
अष्टैश्वर्यमुखान् प्रदाय ददिथ प्रदाजददिथ स्वेनैव चान्ते वधम् स्वेनैव चान्ते वधम् स्वेनैव चान्ते वधम् अत्रेः पुत्रतया पुरा त्वम् अत्रेः पुत्रतया पुरा त्वम् अत्रेः पुत्रतया पुरा त्वम् अनसूयायां हि दत्ताभिधः अनसूयायां हि दत्ताभिधः अनसूयायां हि दत्ताभिधः अत्रेः पुत्रतया पुरा त्वमनसूयायां हि दत्ताभिधः अत्रेः पुत्रतया पुरा त्वमनसूयायां हि दत्ताभिधः अत्रेः पुत्रतया पुरा त्वमनसूयायां हि दत्ताभिधः जातः शिष्यनिबन्धतन्द्रितमनाः जातः शिष्यनिबन्धतन्द्रितमनाः जातः शिष्यनिबन्धतन्द्रितमनाः स्वस्थश्चरन् कान्तया स्वस्थश्चरन् कान्तया स्वस्थश्चरन् कान्तया जातः शिष्यनिबन्धतन्द्रितमनाः स्वस्थश्चरन् कान्तया जातः निबन्धतन्द्रितमनाः स्वस्थश्चरन् कान्तया जातः शिष्यनिबन्धतन्द्रितमनाः स्वस्थश्चरन् कान्तया दृष्टो भक्ततमेन दृष्टो भक्ततमेन दृष्टो भक्ततमेन हेहयमहीपालेन तस्मै वरान् हे हजमहीपालेन तस्मै वरान् हे हजमहीपालेन तस्मै वरान् दृष्टो भक्ततमेन हेहयमहीपालेन तस्मै वरान् दृष्टो भक्ततमेन हे हजमहीपालेन तस्मै वरान् दृष्टो भक्ततमेन हे हजमहीपालेन तस्मै वरान् अष्टैश्वर्यमुखान् प्रदाय अष्टैश्वर्यमुखान् प्रदाय अष्टैश्वर्यमुखान् प्रदाय ददिथः स्वेनैव चान्ते वधम् ददिथः स्वेनैव चान्ते वधम् ददिथः स्वेनैव चान्ते वधम् अष्टैश्वर्यमुखान् प्रदाय ददिथः स्वेनैव चान्ते वधम् अष्टैश्वर्यमुखान् प्रदाय ददिथः स्वेनैव चान्ते वधम् अष्टैश्वर्यमुखान् प्रदाय ददिथः स्वेनैव चान्ते वधम् अत्रेः पुत्रतया पुरा त्वमनसूयायां हि दत्ताभिधः जातः शिष्यनिबन्धतन्द्रितमनाः स्वस्थश्चरन् कान्तया दृष्टो भक्ततमेन हे हजमहीपालेन तस्मै वरान् अष्टैश्वर्यमुखान् प्रदाय ददिथः स्वेनैव चान्ते वधम् गुड
Next is Arjun, next shloka. This, the second line is Shishya Nibandha Tandrita Manaha. I'm just taking it as an example to tell something. And now Amogha itself found it a little difficult. So long words are always difficult to pronounce. The first time you see them, they look very, why is it so long? You do not get how to pronounce it. That's why when you are listening, when I'm teaching, I split it at some particular phrases. So when you are practicing or when you're trying to recite, what you do is you say it like that. Say it as Shishya Nibandha Tandrita Manaha. Then together you can say Shishya Nibandha Tandrita Manaha. When you, in your mind, it should be registered that Shishya Nibandha is one word, Tandrita Manaha is the next word. Then your mind will read it as two words, even though it is present as a long one single word there. So a lot of people I've seen, even during student recitations and other parayanams, when you see a long word, you just get some kind of fear or some confidence reduces. And therefore, you read it somehow. You just say there are some letters there, let me put in some letters and read it. So that should not. Make it simple. Listen to how the record teaching is, or put lines. When I am teaching, in your own book, you can put a line in the pencil. Shishya Nibandha Tandrita Manaha. Then that makes your mind look at it as one word, a smaller word, which makes it easier to pronounce. It is not difficult to pronounce. There is no difficult letter there. It is just the word itself is long. The samasa is long. Similar with many other shlokas here. So you can put a line there and say, I can take a slight pause anywhere over here. And basically it should get registered in the head that those are different words. That is, though it's a samastapada, this is one meaning, that's a meaning, then together they form a whole word. So it's okay to take a very slight pause, or basically makes it easier to recite. So when you find it difficult to read through big words, make an effort like this by putting a line or remembering that that's where the word ends. That is important. That's how you improve in reading other new shlokas also. This is not only for this grantha. When you come across a new shloka, if you take up Ramayana or Bhagavatam, then you want to read it, you should be able to pause at such places. Second shloka, Arjuna. Satyam kartum. Satyam kartum. Satyam kartum. Your name. Atharjunasya. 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 Chavaram. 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 Tachakti matranatam. Tachakti matranatam. Tachakti matranatam. Brahmadveshi. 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 Tadakhilam. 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 Nripakulam. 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 Antuncha. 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 Bhumerbharam. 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 Sanjataha. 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 Jamadagnitaha. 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 Bhrugukule. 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 Tvam renukayam hare. Tvam renukayam hare. Tvam renukayam hare. Ramo nama. Ramo nama. Ramo nama. Tadatmajeshu. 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 Avarajaha. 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 Pitroradhaha. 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 Sammadam. Sammadam. Sammadam.
सत्यं कर्तुमथ सत्यं कर्तुमथ सत्यं कर्तुमथ अर्जुनस्य च वरम् अर्जुनस्य च वरम् अर्जुनस्य च वरम् तच्छक्तिमात्रानतम् तच्छक्तिमात्रानतं तच्छक्तिमात्रानतं ब्रह्मद्वेषितदाखिलम् ब्रह्मद्वेषितदाखिलं ब्रह्मद्वेषितदाखिलं नृपकुलं हन्तुं च नृपकुलं हन्तुं च नृपकुलं हन्तुं च भूमेर्भरम् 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 सञ्जातो जमदग्नितः सञ्जातो जमदग्नितः सञ्जातो जमदग्नितः भृगुकुले त्वम् भृगुकुले त्वं भृगुकुले त्वं रेणुकायां हरे रेणुकायां हरे रेणुकायां हरे रामो नाम रामो नाम रामो नाम तदात्मजेष्ववरजः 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 पित्रोरधाः सम्मदम् पित्रोरधाः सम्मदम् पित्रोरधाः सम्मदम् सत्यं कर्तुमथार्जुनस्य च सत्यं कर्तुमथार्जुनस्य च सत्यं कर्तुमथार्जुनस्य च वरं तच्छक्तिमात्रानतम् वरं तच्छक्तिमात्रानतं वरं तच्छक्तिमात्रानतं सत्यं कर्तुमथार्जुनस्य च वरं तच्छक्तिमात्रानतम् सत्यं कर्तुमथार्जुनस्य च वरं तच्छक्तिमात्रानतं सत्यं कर्तुमथार्जुनस्य च वरं तच्छक्तिमात्रानतम् ब्रह्मद्वेषितदाखिलं नृपकुलम् ब्रह्मद्वेषितदाखिलं नृपकुलं ब्रह्मद्वेषितदाखिलं नृपकुलम् हन्तुं च भूमेर्भरम् हन्तुं च भूमेर्भरम् हन्तुं च भूमेर्भरम् ब्रह्मद्वेषितदाखिलं नृपकुलं हन्तुं च भूमेर्भरम् ब्रह्मद्वेषितदाखिलं नृपकुलं हन्तुं च भूमेर्भरम् ब्रह्मद्वेषितदाखिलं नृपकुलं हन्तुं च भूमेर्भरम् सञ्जातो जमदग्नितः सञ्जातो जमदग्नितः सञ्जातो जमदग्नितः भृगुकुले त्वं रेणुकायां हरे भृगुकुले त्वं रेणुकायां हरे भृगुकुले त्वं रेणुकायां हरे सञ्जातो जमदग्नितो भृगुकुले त्वं रेणुकायां हरे
सञ्जातो जमदग्नितो भृगुकुले त्वं रेणुकायां हरे That is not twan. When ra comes, it is tvam. Proper makar. sorry सञ्जातो जमदग्नितो भृगुकुले त्वं रेणुकायां हरे सञ्जातो Ramo nama tadatmajeshu. रामो नाम तदात्मजेषु Avarajah pitro radhas sammadam. ववरजः पित्रो Avarajah. रथा अवरजः पित्रो रथाः सम्मदम् अवरजः पित्रो रथाः सम्मदम् Ramo nama tadatmajeshvavarajah pitro radhas sammadam. रामो नाम तदात्मजेष्वरजः पित्रो रथाः सम्मदम् रामो नाम तदात्मजेष्वरजः पित्रो रथाः सम्मदम् सत्यं कर्तुमथार्जुनस्य च वरं सत्यं कर्तुमथार्जुनस्य च वरं तच्छक्तिमात्रानतं ब्रह्मद्वेषि तदाखिलं नृपकुलं हन्तुं च भूमेर्भरम् सञ्जातो जमदग्नितो भृगुकुले त्वं रेणुकायां हरे रामो नाम तदात्मजेष्वरजः पित्रो रथाः सम्मदम् Good. Next, Spurti. Last shloka for today. Third. Labdhamnaya ganaha चतुर्दशवयाः गन्धर्वराजे मनाक आसक्तांकिल मातरं प्रति पितुः क्रोधाकुलस्य आज्ञया ताताज्ञातिग सोदरैः सममिमां चित्वाथ शान्तात् पितुः तेषां जीवन योगमापिथ वरं माता च
तेदाद्वरान् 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 लब्धाम्नाय गणः लब्धाम्नाय गणः लब्धाम्नाय गणः चतुर्दशवयाः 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 गन्धर्वराजे मनाक् गन्धर्वराजे मनाक् गन्धर्वराजे मनाक् आसक्तां किल मातरम् आसक्तां किल मातरम् आसक्तां किल मातरम् प्रतिपितुः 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 क्रोधाकुलस्याज्ञया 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 ताताज्ञातिगसोदरैः तादाज्ञातिगसोदरैः तादाज्ञातिगसोदरैः सममिमां छित्त्वाथ सममिमां छित्त्वाथ सममिमां छित्त्वाथ शान्तात् पितुः शान्तात् पितुः शान्तात् पितुः तेषां जीवनयोगम् तेषां जीवनयोगं तेषां जीवनयोगम् आपिथवरं माता च आपिथवरं माता च आपिथवरं माता च तेदाद्वरान् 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 लब्धाम्नाय गणश्चतुर्दशवयाः लब्धाम्नाय गणश्चतुर्दशवयाः लब्धाम्नाय गणश्चतुर्दशवयाः गन्धर्वराजे मनाक् गन्धर्वराजे मनाक् गन्धर्वराजे मनाक् लब्धाम्नाय गणश्चतुर्दशवया गन्धर्वराजे मनाक् लब्धाम्नाय गणश्चतुर्दशवया गन्धर्वराजे मनाक् लब्धाम्नाय गणश्चतुर्दशवया गन्धर्वराजे मनाक् आसक्तां किल मातरं प्रति आसक्तां किल मातरं प्रति आसक्तां किल मातरं प्रति पितुः क्रोधाकुलस्याज्ञया पितुः क्रोधाकुलस्याज्ञया पितुः क्रोधाकुलस्याज्ञया आसक्तां किल मातरं प्रति पितुः क्रोधाकुलस्याज्ञया आसक्तां किल मातरं प्रति पितुः क्रोधाकुलस्याज्ञया आसक्तां किल मातरं प्रति पितुः क्रोधाकुलस्याज्ञया ताताज्ञातिगसोदरैः समम् तादाज्ञातिगसोदरैः समम् तादाज्ञातिगसोदरैः समम् इमां छित्त्वाथ शान्तात् पितुः इमां छित्त्वाथ शान्तात् पितुः इमां छित्त्वाथ शान्तात् पितुः ताताज्ञातिगसोदरैः सममिमां छित्त्वाथ शान्तात् पितुः तादाज्ञातिगसोदरैः सममिमां छित्त्वाथ शान्तात् पितुः
ताताज्ञातिगसोदरैः सममिमान् छित्त्वाथ शान्तात् पितुः तेषां जीवनयोग्यमापिथ योग्यमापिथ sorry तेषां जीवनयोगमापिथ तेषां जीवनयोगमापिथ तेषां जीवनयोगमापिथ वरं माता च ते दाद्वरान् वरं माता च ते दाद्वरान् वरं माता च ते दाद्वरान् तेषां जीवनयोगमापिथ वरं माता च ते दाद्वरान् तेषां जीवनयोगमापिथ वरं माता च ते दाद्वरान् तेषां जीवनयोगमापिथ वरं माता च ते दाद्वरान् लब्धाम्नाय गणश्चतुर्दश वया गन्धर्वराजे मनाक् आसक्तां किल मातरं प्रतिपितुः क्रोधाकुलस्याज्ञया ताताज्ञातिगसोदरैः सममिमान् छित्त्वाथ शान्तात् पितुः तेषां जीवनयोगमापिथ वरं माता च ते दाद्वरान्. Very good. Now I will recite 35th Dashakam fully and these 3 shlokas, and then we will take some questions. No student recitation today also. अथ पञ्चत्रिंशत्तमं दशकं नीतः सुग्रीवमैत्रीं तदनु हनुमता दुन्दुभेः कायमुच्चैः क्षिप्त्वाङ्गुष्ठेन भूयो लुलुविथ युगपत्पत्रिणा सप्तसालान् हत्वा सुग्रीवघातोद्यतमतुलबलं वालिनं व्याजवृत्त्या वर्षावेलामनैषीर्विरहतरलितस्त्वं मतङ्गाश्रमान्ते सुग्रीवेणानुजोक्त्या सभयमभियताव्यूहितां वाहिनीं ताम् वृक्षाणां वीक्ष्य दिक्षुद्रुतमथ दयितामर्गणायावनं राम सन्देशं चाङ्गुलीयं पवनसुतकरे प्रादिशो मोदशाली मार्गे मार्गे ममार्गे कपिभिरपि तदा त्वत्प्रिया सप्रयासैः त्वद्वार्ता कर्णनोद्यद्गरुदुरुजवसम्पाति सम्पाति वाक्य प्रोत्तीर्णार्णोधिरन्तर्नगरि जनकजां वीक्ष्य दत्त्वाङ्गुलीयम् प्रक्षुद्योद्यानमक्षक्षपणचणरणः सोढबन्धो दशास्यम् दृष्ट्वा प्लुष्ट्वा च लङ्कां झटिति स हनुमान् मौलिरत्नं ददौ ते त्वं सुग्रीवाङ्गदादिप्रबलकपि च मोचक्रविक्रान्तभूमि चक्रोऽभिक्रम्य पारे जलधि निशिचरेन्द्रानुजाश्रीयमाणः तत्प्रोक्तां शत्रुवार्तां रहसि निशमयन् प्रार्थनावार्थ्यरोषप्रास्ताग्नेयास्त्र तेजस्त्रसदुदधिगिरा लब्धवान् मध्यमार्गम् कीशैराशान्तरोपाहृतगिरिनिकरैः सेतुमाधाप्ययातः यातोऽन्यामर्द्यदंष्ट्रा नखशिखरिशिलासालशस्त्रैः स्वसैन्यैः व्याकुर्वन् सानुजस्त्वं समरभुवि परं विक्रमं शक्रजेत्रा
वेगान्नागास्त्रबद्धः पतगपतिगरुन्मारुतैर्मोचितो भूः सौमित्रिस्त्वत्र शक्तिप्रहृति गलदसुर्वात जानीत शैलघ्राणात् प्राणानुपेतो व्यकृणुत कुसृतिश्लाघिनं मेघनादम् मायाक्षोभेषु वैभीषणवचनहृतस्तम्भनः कुम्भकर्णम् सम्प्राप्तं कम्पितोर्वीतलमखिलचमो भक्षिणं व्यक्षिणोस्त्वम् गृह्णन् जम्भारि सम्प्रेषितरथकवचौ रावणेनाभियुध्यन् ब्रह्मास्त्रेणास्य भिन्दन् गलततिमबलामग्निशुद्धां प्रगृह्णन् देवश्रेणीवरोज्जीवितसमरमृतैरक्षतैर्ऋक्षसङ्घैः लङ्काभर्त्रा च साकन्निजनगरमगाः सप्रियः पुष्पकेण प्रीतो दिव्याभिषेकैरयुतसमधिकान् वत्सरान् पर्यरंसीः मैथिल्यां पापवाचा शिव शिव किल तां गर्भिणीमभ्यहासीः शत्रुघ्नेनार्दयित्वा लवणनिशिचरं प्रर्दयः शूद्रपाशम् तावद्वाल्मीकिगेः कृतवसतिरुपासूत सीतासुतौ ते वाल्मीकेस्त्वत्सुतोद्गापितमधुरकृते राज्ञया यज्ञवाटे सीतां त्वय्याप्तुकामे क्षितिमविशदसौ त्वञ्च कालार्थितो भूः हेदोः सौमित्रिघाती स्वयमथ सरयूमग्ननिःशेषभृत्यैः साकन्नाकं प्रयातो निजपदमगमो देववैकुण्ठमद्यम् सोऽयं मर्त्यावतारस्तव खलु नियतं मर्त्यशिक्षार्थमेवम् विश्लेषार्तिर्निरागस्त्यजनमपि भवेत् कामधर्मातिसक्त्या नो चेत् स्वात्मानुभूतेः क्वनु तव मनसो विक्रिया चक्रपाणे सत्वं सत्वैकमूर्ते पवनपुरपते व्याधुनुव्याधितापान् इति श्रीमन्नारायणीये श्रीरामावतारं नाम 35तमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन् नमस्ते। अत्रेः पुत्रतया पुरा त्वमनसूयायां हि दत्ताभिधः जातः शिष्यनिबन्धतन्द्रितमनः स्वस्थश्चरन् कान्तया दृष्टो भक्ततमेन हेहयमहीपालेन तस्मै वरान् अष्टैश्वर्यमुखान् प्रदाय ददिथः स्वेनैव चन्ते वधम् सत्यं कर्तुमथार्जुनस्य च वरं तच्छक्तिमात्रानतं ब्रह्मद्वेषि तदाखिलं नृपकुलं हन्तुं च भूमेर्भरम् सञ्जातो जमदग्नितो भृगुकुले त्वं रेणुकायां हरे रामो नाम तदात्मजेष्वरजः पित्रोरधाः सम्मतम् लब्धाम्नाय गणश्चतुर्दशवया गन्धर्वराजे मनाक् आसक्तां किल मातरं प्रतिपितुः क्रोधाकुलस्याज्ञया ताताज्ञातिकसोदरैः सममिमां छित्त्वाथ शान्तात् पितुः तेषां जीवनयोगमापिथ वरं माता च ते दाद्वरान्. But that is today's. Anybody has any questions? You can raise your hand. Any comments? Any questions? Venkateshwara Gopala, then Shubha Ganesh. Sir, in this last shloka, that is third one, in the 36th, the yajñaya or yajña?
Where in second line is it? Second line. Yagya. It is Akulasya Ajnaya. The word is Ajnaya. Akulasya Ajnaya Santi Akulasya Ajnaya. Okay. Why this Parashurama Avataram is coming after Rama Avataram? That I think Bhattatri just wanted to also in the Bhagavatam the stories are not in order. Mm-hmm. And Bhattatri also does not always follow the order. If you see that Naranarayana Avatara came in 17th Dashakam, that comes only the 12th skandha of the Bhagavata after Krishna Avatara. That is where it is explained. Similarly, he just puts he just wanted to continue that Ambarish Charitam happened, then Rama Avatara also to that way. Also, it comes after Rama Avatara. Though timeline wise, it is before Rama Avatara. It comes after Rama Avatara. It is the But this Narayaniam is important. Even the Krishna Avatara, you see later, he interpolates Mahabharata stories so that it fits into Dashaka, and then he has his he covers everything. That's all. The main this thing is Krishna Avataram, Narayaniam. Main coverage. That is same. Bhagavata also, the Dashamaskandha, the Krishna Avatara is the biggest. It's almost half of Bhagavata. Similarly, here 1/3 there, but here almost 60% is that. Thank you. After 37, it's fully Krishna Avatara, nothing else. Krishna Avatara. The Markandeya Upakhyan 97th Dashaka. Next week we'll finish this, and then the next week if we start Krishna Avatara. Okay, thank you. Thank you. Shubha Ganesh. I don't know. Shubha Ganesh. You can speak, or Kalyani Rajagopalan, then Panchanadam Mahodaya. Kalyani Rajagopalan, you can unmute yourself. Ram. In Dashakam 34, in the second line, is that Kimishwa Dadushi Dasharatha Shamabrute Paya Sakyam, or is there any ir sound is there? Paya Sakyam or No, whatever is given, it is Griyam, Ga, Ra, and Ya. Ga, Ra, Ya. Griyam. Paya Sakyam. Paya Sakyam. Yeah. Ga, Ra, and Ya. Paya Sagriyam. Paya Sagriyam. Correct. Correct, sir? Okay. Correct. Thank you. Dhanyavad ji. Panchanadam Mahodaya. Namaskaram. Can you hear me? Yes, very well. When I'm seeing these verses written, the Samasapadas are written together and then this one there. Sometimes, for example, in one of the verses, I forget it is the 8th or 9th of Sloka of 35, Sakam Nakam. When you put the Sakam Nakam, so they sound better. The Sandhi is also mixed together. So my general question is, when they compose, when they write these verses, yes, do they follow any special order? And I understand everybody has got a different Pata Vedas, but the way they say, because Sak and Nakam would have been together better when you say this particular one. So my question is there any defined rule, or it is still flexible? No, it is flexible. There is no defined rule. It is all left to the Kavi. Only the Chandas, that rule is there. These are called prasa, that he comes up with such nice words, that's all. He puts them together, it sounds very nice. That is, there is no such rules as to which word should come before which word. There is nothing like that. In Vyakarana, you have to hold on to Vyakarana. Some phrases sometimes will have to come together, but otherwise it is all flexible. Because one of the very earlier books published in 1800, I think one of the foreigners have published it. He had made a statement. There are two ways of writing Sanskrita. One is combine the words together, just like we do in English. The other one is every letter is separately written. You just have to read them. Do you know of any of those rules? Like, for example, Valmiki, Spot, Va, Il, Ni, separate. They are not touching each other. And then you just read them like this. Was there any
No. The pada should always be written together. I don't know how this letter by letter came. Maybe that came because of some printing. This thing I do not know. But letter by letter, it was never written. See, whether the sandhi is done or not done is left to both the poet and the reader himself. Actually, you can read every sandhi. You can separate and read. You can say Valmikehe Tvatsudodgapita Madhura Kritehe Ajnaya Yajnavate. You can read like that. There is no mistake, nothing at all. So that splitting the sandhi, like splitting pada by pada is allowed. Splitting the sandhi within the samasta pada is not allowed unless you want the meaning or you want to take a pause. That is okay, but it is not inside a samasa. The sandhi should always be there. For example, you can't split Tvatsudodgapitar Madhura Kritehe is one word. It has to be said together, technically speaking. But you can say Tvatsuta Udgapita Madhura Kritehe. Whether if you are thinking of the meaning and saying it like that, you can tell it. But that is one pada and it has to be said together. Otherwise, sandhi can be split anywhere. That is in between the padas. You can tell it as you want. And whichever prasa comes, whichever way you find it best, whichever way it is easy, whichever way it is nice to listen. So all that together, you just make a decision and tell it. That's all. Then another question is, why is it Krishna given so much importance, almost more than half of the text treatise on Krishna Avatar? I think it is because Bhagavatam is like that. That's all. He has exactly gone behind Bhagavatam, and remaining part, if you see in Bhagavatam also the first 9 skandhas, all the stories he has covered. There is nothing that he has missed out at all. There is only Jada Bharata Upakhyana, one thing he has missed out, and Puranjana Upakhyana, which is a few chapters in the 4th skandha somewhere. So the one is Puranjana Upakhyana, which is very Vedantic treatment of the issue. And Jada Bharata Upakhyana, which is that Jnani Upakhyana, Rishabha Yogeshwar also he covered. So only these 2 stories as such, that also Puranjana Upakhyana, you can't call it a story. It is an allegorical meaning for Vedanta. And Jada Bharata is the only Upakhyana, which that also he mentioned Bharata, the king. The next 2 lives he did not mention, that's all. So he has covered all the stories, nothing he has missed out. Only in Krishna Avatara, there is a lot of stories come. Everywhere else in the Bhagavata, what happens is along with stories, more than half of that story would be some Vedanta Upadesha, something like that, like we saw in Kapilopadesha. Most of it would be some stuti, some Upadesha, that's how it is. So he has covered all the stories. He has left all the stutis because all of them would be repeated in the 11th skandha. That is, Ekadasha skandha is full of Upadesha of Krishna to Uddhava, where he is giving that Upadesha, complete Vedantic Upadesha. So that is completely covered from Dashaka 91 to 98. So if he tells those stutis or upadeshas here, if he tries to compress them, then it would be kind of a repetition in a grantha where you are trying to compress. Otherwise, every story is neatly touched. There are some small charitas in 9th skandha, which even many people do not tell. It is all about the Surya Vamsha, Chandra Vamsha and all. Very small anecdotes. Each one is a few shlokas here and there. Other than that, all the stories, you see all the avatars have been touched. There's no avatara that has been missed out. Very nice. There is so much detail in the Bhagavata. That is why same detail here. Dhanyavada. Thank you. Shubha Ganesh, then Vatsala Jambunath. Ram Guruji. Can you hear me? Yeah, I can hear you. Tell me. Sir, did you get the parcel? Courier parcel? Yeah. I will talk to you about that later. I will mail you. Okay, sir. I received it yesterday. Okay, sir. Thank you. That's what I wanted to know. Thank you, sir. Ram. Prabhakara Rao Vidaparthi. Vatsala Jambunath. Namaste, sir. Okay. Prabhakara Rao, you speak. Yes. Namaste, sir. Namaste. In 36 Dashakam, first sloka, 3rd line, Dushto Bhaktatamena He Haya. Is it He Haya or Hai Haya? Both are allowed. Hai Haya, He Haya, both are allowed. He Haya Sedam, Hai Haya. Both padas are there. We stick He Haya. Dhanyavad. Vatsala Jambunathan, then Mohana Sundara Raja. Vatsala Jambunathan, you can talk. You can unmute yourself and then talk.
Ram Ram. Can you hear me? Yes. In sloka number 34, third sloka, Maricham Travavidya Makachirachisare Anya Rakshamsi Nignan Kalyan Kurvan Ahalyam ya Nahalyam Kurvan Nahalyam Patipatangarasa. Whether it is Kurvan Nahalyam. If you tell it Kurvan, if you split, then Ahalyam. So together Ahalyam. Talking about Ahalyam. Ahalya, okay. And the third, previous sloka number 2, Yado Bustadavasa Munikadita Manudanmanta Shantatvaketaha Nuranama. How do you pronounce that Ram, that one? Nrina. Yes. Nrina. Acha, Nurnam Tranaya Pane Munivachana Pala Tatakam Patayitva Laptva Smartrasa Jalam Munivana Kamano Deva Siddhashramakyam. Is it okay? Yeah, okay. You're doing the same thing. That big words you are missing, jumbling the letters. As I said today, go through it slowly. The letters are not. It is not what is there in the book. You said some other thing. Oh, Jalam Munivana Kamano Deva Siddhashramakyam. So no. You practice. You listen and practice. A lot of practice is required for the bigger words. Okay. Thank you very much, Ram Ram. Prabhakara Rao, are you over? Mohana Sundararajan. Mohana Sundararajan, you can unmute and speak. Hello, can you hear me, sir? Yes, I can. Guruji, Ram. happy congratulations for your marriage. Wish you both a very, very happy married life. God bless you forever. And another thing, sir, after Narayanam, we would like you to teach us Bhagavatam also. That Guru Ayappan's grace, Bhagavan's grace, Narayanam itself will take another year and a half or even couple of years more. I know that I don't want to put a full stop for your teaching, sir. Yes. Why I'm most interested in it. I'll be teaching many other courses are in the anvil. Many things they are telling. I see. Okay, anyway, sir. Sir, your mail ID, Rama Vyoma. What's your mail ID? It is there on the slide itself. Every slide it is there. I will write a mail to you personally, sir. Thank you. Yes. Thank you. Ram Ram. That is all for today. Everybody is done. Sarvebhyaha Ram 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 Shubha Ratrihi Narayana Akhila Guru Bhagavan Namaste Agrima Saptahante Shanivasare Dakshyamaha.